मन्त्रमात्रिका पुष्पमालास्तवः श्लोकं प्रथमश्लोकं कल्लोल्लोल्लसित अमृताब्दिलहरी मध्ये विराजन् मणिद्वीपे कल्लोल्लोल्लसित अमृताब्दिलहरी मध्ये विराजन् मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले रत्नस्तम्भसहस्रनिर्मितसभामध्ये विमानोत्तमे चिन्तारत्नविनिर्मितं जननि ते सिंहासनं भावये कल्लोल्लसित अमृताभिलहरी मध्ये विराजन् मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले रत्नस्तम्भसहस्रनिर्मितसभामध्ये विमानोत्तमे चिन्तारत्नविनिर्मितं जननीते सिंहासनं भावये कल्लोल्लोल्लसित अमृताभिलहरी मध्ये विराजन् मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले रत्नस्तम्भसहस्रनिर्मितसभामध्ये विमानोत्तमे चिन्तारत्नविनिर्मितं जननीते सिंहासनं भावये श्लोकाटु एणाङ्गानल भानुमण्डल लसत् श्रीचक्र मध्ये स्थितां बालार्कद्युति भासुरां करतलैः पाशांकुशौ बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्भ वस्त्रान्वितां तां त्वां चंद्रकलावतं समकुटां चारुस्मितां भावये द्वितीय श्लोकः एणाङ्गानलभानुमण्डनलसत् श्रीचक्रमध्ये स्थिता बालार्कद्युतिभासुरां करतलैः पाशाकुशौ बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्भ वस्त्रान्वितां तां त्वां चन्द्रकलावतं समकुटां चारुस्मितां भावये एणाङ्गानलभानुमण्डललसत् श्रीचक्रमध्ये स्थिता बालार्कद्युतिभासुरां करदलैः पाशाकुशौ बिभ्रतीं च
चापम् बाणमपि प्रसन्नवदनां कौसुम्भवस्रान्वितां तां त्वां चन्द्रकलावतं समकुटां चारुस्मितां भावये। श्लोकात्री ईशानादिपदं शिवैकफलदं रत्नासनं ते शुभं पाद्यं कुङ्कुमचन्दनादिभरितैः अर्घ्यं सरत्नाक्षतैः शुद्धैराजमनीयकं तव जलैः भक्त्या मया कल्पितं कारुण्यामृतवारिधे तदखिलं सन्तुष्टये कल्पताम्। तृतीय श्लोकम् ईशानादिपदं शिवैकफलदं रत्नासनं ते शुभं पाद्यं कुङ्कुमचन्दनादिभरितैः अर्घ्यं सरत्नाक्षतैः शुद्धैराजमनीयकं तव जलैः भक्त्या मया कल्पितं कारुण्यामृतवारिधे तदखिलं सन्तुष्टये कल्पताम्। ईशानादिपदं शिवैकफलदं रत्नासनं ते शुभम् आद्यं कुङ्कुमचन्दनादिभरितैः अर्घ्यं सरत्नाक्षतैः शुद्धैः राजमनीयकं तव जलैः भक्त्या मया कल्पितं कारुण्यामृतवारिधे तदखिलं सन्तुष्टये कल्पता। श्लोका 4 लक्ष्ये योगिजनस्य रक्षित जगज्जाले विशाले क्षणे प्रालेयाम्बु पटीर कुंगुम लसत कर्पूर मिश्रोदकैहि गोक्षीरैरपि नारिकेल सलिलैहि शुद्धोदकैहि मंत्रितैहि स्नानं देवी दिया मयि एतत् अखिलं संतुष्टये कल्पताम्। लक्षे योगिजनस्य रक्षित जगज्जाले विशाले क्षणे प्रालेयाम्बुपटीरकुङ्कुमलसत् कर्पूरमिश्रोदकै गोक्षीरैरपि नारिकेलसलिलैः शुद्धोदकैर्मन्त्रितैः स्नानं देवी धिया मयैतदखिलं सन्तुष्टये कल्पताम्। लक्षे योगिजनस्य रक्षित जगज्जाले विशाले क्षणे
ప్రాళేయాంబుపటీర కుంకుమల సత్కర్పూరమిశ్రోదకై గోక్షీరైరపి నారికేల సలిలై శుద్ధోదకైర్మంత్రితైః స్నానం దేవీ ధియామయైతదఖిలం సంతుష్టయే కల్పతాం. చత్వారః శ్లోకః. శ్లోక 5. హ్రీంకారాంకిత మంత్రలక్షిత తనో హేమాచలాత్ సంచితైః హేమాచలాత్ సంచితైః రత్నైః రుజ్వలముత్తరీయ సహితం కౌసుంభవర్ణాం శుకం ముక్తాసంతతి యజ్ఞసూత్రమమలం సౌవర్ణతంతూద్భవం. దత్తం దేవి ధియామయైతదఖిలం సంతుష్టయే కల్పతాం. హ్రీంకారాంకిత మంత్రలక్షితతనో హేమాచల సంచితైః రత్నైరుజ్వలముత్తరీయ సహితం కౌసుంభవర్ణాం శుకం ముక్తా సంతతి యజ్ఞసూత్రమమలం సౌవర్ణతంతూద్భవం. దత్తం దేవి ధియామయైతదఖిలం సంతుష్టయే కల్పతా. వికారాంకిత మంత్రలక్షితతనో హేమాచలాత్ సంచితైః రత్నైరుజ్వలముత్తరీయ సహితం కౌసుంభవర్ణాం శుకం ముక్తా సంతతి యజ్ఞసూత్రమమలం రుజ్వలముత్తరీయ సహితం కౌసుంభవర్ణాం శుకం ముక్తా సంతతి యజ్ఞసూత్రమమలం సౌవర్ణతంతూద్భవం. దత్తం దేవీ ధియామయైతదఖిలం దత్తం దేవి ధియామయైతదఖిలం సంతుష్టయే కల్పతా. పంచమ శ్లోక. హంసైరపి అతిలోభనీయ గమనే హారావళీ ముజ్వలాం ఇందోలద్యుతి హీరపూరితతరే హేమాంగదే కంకణే మంజీరౌ మణికుండలే మకుటమపి అర్ధేందుచూడామణీ నాసామౌక్తిక మంగుళీయ కటకౌ కాంచీమపి స్వీకురు. హంసైరపి అతిలోభనీయ గమనే హారావళీముజ్వలాం హిందోళద్యుతి హీరపూరితతరే హేమాగదే కంకణే మంజీరౌ మణికుండలే మకుటమపి అర్ధేందుచూడామణిం నా
దిగమంగునియ కటకో కాజీమపి స్వీకురు హంసేరపి అతి లోభనీయ గమనే హంసేరప్యతి లోభనీయ గమనే ఆరావలి ముజ్వలాం హిందోనద్యుతి హీరపూరిత తరే హేమాంగదే కంకణి మంజీరో మణికుండలే మకుటమభి అధేదు చూడామణి నాసా మౌక్తిక మంగులీయ కటకౌ కాంచీమపి స్వీకురు. సర్వాంగే ఘనసార కుంకుమ ఘన శ్రీగంధ పంకాంకితం కస్తూరి తిలకం చ ఫాలఫలకే గోరోచనా పత్రకం గండాదర్శన మండలే నయనయోర్ దివ్యాంజనం తేంచితం కంఠాబ్జే మృగనాభి పంకమమలం త్వత్ప్రీతయే కల్పతాం. సప్తమ శ్లోక సర్వాంగే ఘనసార కుంకుమ ఘన శ్రీగంధ పంకాంకితం కస్తూరి తిలకంచ ఫాలఫలకే గోరోచనాపత్రకం గండాదర్శనమండలే నయనయోర్దివ్యాంజనం తేంచితం కంఠాబ్జే మృగనాభి పంకమమలం త్వత్ప్రీతయే కల్పతాం. సర్వాంగే ఘనసార కుంకుమ ఘన శ్రీగంధ పంకాంకితం కస్తూరి తిలకం చ ఫాలఫలకే గోరోచనాపత్రకం గండాదర్శనమండలే నయనయోర్దివ్యాంజనం తేంచితం కంఠాబ్జే మృగనాభి పంకమమలం త్వత్ప్రీతయే కల్పతాం. కల్లారోత్పలమల్లికామరువకైః సౌవర్ణపంకేరుహైః జాతి చంపక మాలతి వకులకైః మందార కుందాదిభిః కేదక్యా కరవీరకైః బహువిధైః క్లుప్తాః స్రజో మాలికాః సంకల్పేన సమర్పయామి వరదే సంతుష్టయే గృహ్యతాం. కేదక్యా కరవీరకైః బహువిధైః క్లుప్తాః స్రజో మాలికాః సంకల్పేన సమర్పయామి వరదే సంతుష్టయే గృహ్యతాం. కల్లారోత్పలమల్లికామరువకైః సౌవర్ణపంకేరుహైః జాతి చంపకమాలతి వకులకైః మందారకుందాదిభిః కేదక్యా కరవీరకైః బహువిధైః క్లుప్తా స్రజోమాలికా సంకల్పేన సమర్పయామి వరదే సంతుష్టయే గృహ్యతాం.
पल्लारोत्पल मल्लिका मरुवकैः सौवर्ण पंखेरुहैः जाति चंपक मालति बकुलकैः मंदार कुंदादिभिः एदक्या करवीरकैः बहुविधैः क्लिप्ताः स्रजो मालिका संकल्पेन समर्पयामि वरदे संतुष्टये गृह्यताम्। हंतारं मदनस्य नन्दयसीयैः अंगैरनंगोज्वलैः भृंगावली नीलकुंतलभरैः बध्नासि तस्याशयम् तानि मानि तवांब कोमलतराणि आमोदलीलागृहाणि आमोदाय दशांगुगुब्बुलु धृतैः धूपैरहं धूपये। नवमश्लोकः। हंतारं मदनस्य नन्दयसीयैः अंगैरनंगोज्वलैः भृंगावली नीलकुंतलभरैः बध्नासि तस्याशयम् तानि मानि तवाम्ब कोमलतराणि आमोदलीलागृहाणि आमोदाय दशांग गुग्गुलु धूपैरहं धूपये। हंतारं मदनस्य नन्दयसीयैः अंगैरनंगोज्वलैः भृंगावली नीलकुंतलभरैः बध्नासि तस्याशयम् तानि मानि तवाम्ब कोमलतराणि आमोदलीलागृहाणि आमोदाय दशांगगुग्गुलु धृतैर्धूपैरहं धूपये। तानि मानि तवाम्ब कोमलतराणि आमोदलीलागृहाणि आमोदाय दशांगगुग्गुलु धूपैरहं धूपये। लक्ष्मीमुज्ज्वलयामि रत्ननिवहो रत्ननिवहोद्भास्वत्तरे मंदिरे मालारूप विलंबितैः मणिमय स्तंभेषु संभावितैः चित्रैः हाटक पुत्रिका करधृतैः गव्यैः धृतैः वर्धितैः दिव्यैः दीपगणैः दियागिरिसुते संतुष्टये कल्पताम्। लक्ष्मीमुज्ज्वलयामि रत्ननिवहोद्भास्वत्तरे मंदिरे मालारूप विलंबितैः मणिमय स्तंभेषु संभावितैः चित्रैः हाटकपुत्रिका करधृतैः गव्यैर्धृतैर्वर्धितैः दिव्यैर्दीपगणैर्धियागिरिसुते संतुष्टये कल्पताम्। लक्ष्मीमुज्ज्वलयामि रत्ननिवहो भास्वत्तरे मंदिरे
मालारूपविलम्बितैः मणिमयस्तम्भेषु सम्भावितैः चित्रैः राटकपुत्रिकाकरधृतैः गव्यैर्धृतैर्वर्धितैः दिव्यैर्दीपगणैर्धिया गिरिसुते सन्तुष्टये कल्पताम्। 11th श्लोक ह्रीङ्कारेश्वरि तप्तहाटककृतैः स्थालीसहस्रैः वृतं दिव्यानं घृतसूपशाखभरितं चित्रान्नभेदं तथा दुग्धान्नं मधुशर्कराधधियुतं माणिक्यपात्रे स्थितं माषापूपसहस्रमम्बसफलं नैवेद्यमावेदये। ह्रीङ्कारेश्वरि तप्तहाटककृतैः स्थालीसहस्रैर्वृतं दिव्यानं घृतसूपशाखभरितं चित्रान्नभेदं तथा दुग्धानं मधुशर्करादधियुतं माणिक्यपात्रे स्थितं माषापूपसहस्रमम्बसफलं नैवेद्यम् आवेदये। 11th श्लोकः ह्रीङ्कारेश्वरि तप्तहाटककृतैः स्थालीसहस्रैर्वृतं दिव्यानं घृतसूपशाखभरितं चित्रान्नभेदं तथा दुग्धानं मधुशर्करादधियुत माणिक्यपात्रे स्थितं माषापूपसहस्रम् अम्बसफलं नैवेद्यमावेदये। ह्रीङ्कारेश्वरि तप्तकाटककृतैः स्थालीसहस्रैर्वृतं दिव्यानं घृतसूपशाखभरितं चित्रान्नभेदं तथा दुग्धानं मधुशर्करादधियुतं माणिक्यपात्रे स्थितं माषापूपसहस्रमम्बसफलं नैवेद्यम् आवेदये। 12th श्लोक सच्चायैर्वरकेतकीदलरुचा ताम्बूलवल्लीदलैः पूगैः भूरिगुणैः सुगन्धिमधुरैः कर्पूरखण्डोज्ज्वलैः मुक्ताचूर्णविराजितैः बहुविधैः वक्त्रम्बुजामोदनैः पूर्णा रत्नकलाचिका तव मुदे न्यस्ता पुरस्तादु मे। सच्चायै वरकेतकीदलरुचा ताम्बूलवल्लीदलैः पूगैर्भूरिगुणैः सुगन्धिमधुरैः कर्पूरखण्डोज्ज्वलैः मुक्ताचूर्णविराजितैः बहुविधैः वक्त्राम्बुजामोदनैः पूर्णा रत्नकलाचिका तव मुदे न्यस्ता पुरस्तादु मे। 12th श्लोकः सच्चायैर्वरकेतकीदलरुचा ताम्बूलवल्लीदलैः
मधुरैः कर्पूरखण्डोज्ज्वलैः मुक्ताचूर्णविराजितैः बहुविधैः वक्त्राम्बुजामोदनैः पूर्णरत्नकलाचिका तव मुदे न्यस्ता पुरस्तादु मे सच्चायैर्वरकेतकीदलरुचा ताम्बूलवल्लीतलैः पूगैर्भूरिगुणैः सुगन्धि मधुरैः कर्पूरखण्डोज्ज्वलैः मुक्ताचूर्णविराजितैः कर्पूरखण्डोज्ज्वलैः मुक्ताचूर्णविराजितैः बहुविधैः वक्त्राम्बुजामोदनैः पूर्णरत्नकलाचिका तव मुदे न्यस्ता पुरस्तादु मे 13th श्लोक कन्याभिः कमनीय कांतिभिः अलंकार अमलारार्तिका पात्रे मौक्तिक चित्र पंक्ति विलसत कर्पूर दीपावलिः उत्तताल मृदंग गीत सहितं नृत्यत्पदाम्बोरुहं मंत्राराधनपूर्वकं सुविहितं नीराजनं गृह्यताम् कन्याभिः कमनीय कांतिभिरलंकारमलारार्तिका पात्रे मौक्तिक चित्र पंक्ति विलसत कर्पूर दीपावलिः उत्तताल मृदंग गीत सहितं नृत्यत्पदाम्भोरुहं मंत्राराधनपूर्वकं सुविहितं नीराजनं गृह्यताम् कन्याभिः कमनीय कांतिभिः अलंकारमलारार्तिका पात्रे मौक्तिक चित्र पंक्ति विलसत कर्पूर दीपावलिः उत्तताल मृदंग गीत सहितं नृत्यत्पदाम्बोरुहं मंत्राराधनपूर्वकं सुविहितं नीराजनं गृह्यताम् कन्याभिः कमनीय कांतिभिरलंकारमलारार्तिका पात्रे मौक्तिक चित्र पंक्ति विलसत कर्पूर दीपावलिः उत्तताल मृदंग गीत सहितं नृत्यत्पदाम्भोरुगं मंत्राराधनपूर्वकं सुविहितं नीराजनं गृह्यताम् नीराजनं गृह्यताम् त्रयोदशः श्लोकः 14th श्लोकः लक्ष्मी मौक्तिक लक्ष कल्पित सिद्ध कल्पित सिद्धश्चत्रं तु धत्ते रसाद इंद्राणी च रतिश्च चामरवरे धत्ते स्वयं भारती वीणा मेण विलोचनाः सुमनसां नृत्यन्ति तद्रागवत् भावैः रांगिक सात्विकैः स्फुटरसं मातस्तदा कर्ण्यताम् लक्ष्मी मौक्तिक लक्षकल्पित सिद्धच्छत्रं तु दत्ते रसाद इंद्राणी च रतिश्च चामरवरे धत्ते स्वयं भारती चामरवरे धत्ते स्वयं भारती वीणामेण विलोचनाः सुमनसां नृत्यन्ति तत् रागवत्
भावैः राङ्गिकसात्विकैः स्फुटरसं मातस्तदा आकर्ण्यताम्। लक्ष्मीर्मौक्तिकलक्षकल्पितसिद्धच्छत्रं तु धते रसाद् इन्द्राणी चलतिश्च चावरवरे धते स्वयं भारती वीणामेण विलोचनाः सुमनसा नृत्यन्ति तत्रागवद्भावैरागिकसात्विकैः स्फुटरसं मातस्तदा कर्ण्यताम्। लक्ष्मीमौक्तिकलक्षकल्पितसिद्धच्छत्रं तु धते रसाद् सिद्धच्छत्रं तु धत्ते रसाद् इन्द्राणी च रतिश्च चामरवरे धत्ते स्वयं भारती वीणामेण विलोचनाः सुमनसा नृत्यन्ति तत्रागवत् भावैः राङ्गिकसात्विकैः स्फुटरसं मातस्तदा कर्ण्यताम्। फिफ्टीन्थ् श्लोक ह्रीङ्कारत्रयसम्पुटेन मनुनोपासे त्रयीमौलिभिः वाक्यैः लक्ष्यतनो तव स्तुतिविधौ को वा क्षमेताम्बिके। सल्लापाः स्तुतयः प्रदक्षिणशतं सञ्चार एवास्तुते संवेशो नमसः सहस्रमखिलं त्वत्प्रीतये कल्पताम्। हृङ्कारत्रयसम्पुटेन मनुनोपास्ये त्रयीमौलिभिः वाक्यैः लक्ष्यतनो तव स्तुतिविधौ को वा क्षमेताम् अम्बिके। सल्लापाः स्तुतयः प्रदक्षिणशतं सञ्चार एवास्तुते संवेशो नमसः सहस्रमखिलं त्वत्प्रीतये कल्पताम्। ह्रीङ्कारत्रयसम्पुटेन मनुनोपास्ये त्रयीमौनिभिः वाक्यैः लक्ष्यतनो तव स्तुतिविधो को वा क्षमेताम्बिके। सल्लापाः स्तुतयः प्रदक्षिणशतं सञ्चार एवास्तुते संवेशो नमसः सहस्रमखिलं त्वत्प्रीतये कल्पताम्। ह्रीङ्कारत्रयसम्पुटेन मनुनोपासे त्रयीमौलिभिः वाक्यैः लक्ष्यतनो तव स्तुतिविधौ को वा क्षमेताम्बिके। सल्लापाः स्तुतयः प्रदक्षिणशतं सञ्चार एवास्तुते संवेशो नमसः सहस्रमखिलं त्वत्प्रीतये कल्पता। पञ्चदश श्लोक 16th श्लोक
श्रीमन्त्राक्षरमालया गिरिसुतां यः पूजयेत् चेतसा सन्ध्यासु प्रतिवासरं सुनियतस्तस्यामलं स्यान्मनः चित्ताम्बोरुहमण्डवे गिरिसुता नृत्तं विधत्ते रसात् वाणी वक्त्र सरोरुहे जलधिजा गेहे जगन्मण्डला श्रीमन्त्राक्षरमालया गिरिसुतां यः पूजयेत् चेतसा सन्ध्यासु प्रतिवासरं सुनियतस्तस्यामलं स्यान्मनः चित्ताम्बोरुहमण्डवे गिरिसुता नृत्तं विधत्ते रसात् वाणी वक्त्र सरोरुहे जलधिजा गेहे जगन्मण्डला षोडश श्लोकः श्रीमन्त्राक्षरमालया गिरिसुतां यः पूजयेत् चेतसा सन्ध्यासु प्रतिवासरं सुनियतस्तस्यामलं स्यान्मनः चित्ताम्बोरुहमण्डपे गिरिसुता नृत्तं विधत्ते रसात् वाणी वक्त्रसरोरुहे जलधिजागे जगन्मंगला 17th श्लोक इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ती सूक्तिसौरभ्यसारैः शिवपदमकरन्दस्य अन्दिनीयं निबद्धा मदयतु शिवपदमकरन्दस्यन्दिनीयं निबद्धा मदयतु कविभृङ्गान् मातृका पुष्पमाला इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ति सूक्तिसौरभ्यसारैः शिवपदमकरन्दस्यन्दिनीयम् निबद्धामदयतु कविभृङ्गान् मातृका पुष्पमाला इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ती सूक्तिसौरभ्यसारैः शिवपदमकरन्दस्यन्दिनीयं निबद्धामदयतु कविभृङ्गान् मातृका पुष्पमाला इति श्रीमच्छङ्करभगवत्पादविरचितः मन्त्रमातृका पुष्पमालास्तवः सम्पूर्णः ॐ शान्ति ॐ शान्ति ॐ शान्ति।